श्री दत्त श्रीदत्तत्रेयं महात्मानं वरदं भक्तवत्सलं प्रपन्नार्तिहरं वन्दे स्मर्तृगामिसनोऽ दीनबन्धुं कृपासिन्धुं सर्वकारणकारणं सर्वरक्षाकरं वन्दे ಸ್ಮ ಗಾಮಿ ಸನೋವತು ಶರಣಾಗತ ದೀನಾರ್ಥ ಪರಿತ್ರಾಣ ಪಾರಾಯಣಂ ನಾರಾಯಣಂ ವಿಭುಂ ವಂದೇ ಸ್ಮ ಗಾಮಿ ಸನೋವತು ಸರ್ವನರ್ಥ ಹರಂ ದೇವಂ ಸರ್ವಮಂಗಳ ಮಂಗಲಂ ಸರ್ವ ಕ್ಲೇಷ ಹರಂ ವಂದೇ ಸ್ಮ ಸನೋವತು ब्रह्मण्यं धर्मतत्वग्निम् भक्तिकीर्तिविवर्धनं भक्ताभीष्टप्रदं वन्दे स्मर्तृगामि सनोवतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसः तापप्रशमनं वन्दे स्मर्तृगामि सनोवतु सर्वरोगप्रशमनं सर्वपीड़ा निवारणम् विपदुद्धरणं वन्दे स्मर्तृगामि सनोवतु जन्म संसारबन्धग्नम स्वरूपानन्ददायकं निश्रेयसपदं वन्दे स्मर्तृगामि सनोवतु जय लाभ कामा धातुर्दत्तस्य यस्तवं भोगमोक्षपदस्येमं प्रपठेत् सुकृति भवेत् इति श्रीदत्तस्तवस्तोत्रं सम्पूर्णम्